जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ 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 जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं
जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ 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 जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि
काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं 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 काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्
जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ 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 जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि
काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिम् तमोरीं सर्वपापघ्नं प्रणतो
जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ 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 जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं